హరే శ్రీనివాస 31వ శ్లోకం. నాలం వా పరమోపకారకమిదం నాలం వా పరమోపకారకమిదం త్వేకం పశూనాం పతే త్వేకం పశూనాం పతే పశ్యన్ కుక్షిగతాశ్చరాచరగణాన్ పశ్యన్ కుక్షిగతాశ్చరాచరగణాన్ బాహ్యస్థితాన్ రక్షితుం బాహ్యస్థితాన్ రక్షితుం సర్వామర్త్యపలాయనౌషధమతిం సర్వామర్త్యపలాయనౌషధమతి జ్వాలాకరం భీకరం జ్వాలాకరం భీకరం నిక్షిప్తం గరళంగళేన గళితం నిక్షిప్తం గరళంగళేన గళితం నోద్గీర్ణమేవ త్వయా నోద్గీర్ణమేవ త్వయా. నాలం వా పరమోపకారకమిదం త్వేకం పశూనాం పతే పశ్యన్ కుక్షిగతాశ్చరాచరగణాన్ బాహ్యస్థితాన్ రక్షితుం సర్వామర్త్యపలాయనౌషధమతి జ్వాలాకరం భీకరం నిక్షిప్తం గరళంగళేన గళితం నోద్గీర్ణమేవ త్వయా. జ్వాలోగ్రः सकलामरातिभयदः ज्वालोग्रः सकलामरातिभयदः क्ष्वेलं कथं वा त्वया क्ष्वेलं कथं वा त्वया दृष्टः किञ्च करे धृतः करतले दृष्टः किञ्च करे धृतः करतले किं पक्वजम्बूफलं किं पक्वजम्बूफलं जिह्वायां निहितश्च सिद्धघुटिका जिह्वायां निहितश्च सिद्धघुटिका वाकण्ठदेशे भृतः वाकण्ठदेशे भृतः किं ते नीलमणिर्विभूषणमयम् किं ते नीलमणिर्विभूषणमयम् शम्भो महात्मन् वद शम्भो महात्मन् वद. ज्वालोग्रः सकलामरातिभयदः क्ष्वेलं कथं वा त्वया दृष्टः किञ्च करे धृतः करतले किं पक्वजम्बूफलम् जिह्वायां निहितश्च सिद्धघुटिका वाकण्ठदेशे भृतः किं ते नीलमणिर्विभूषणमयम् शम्भो महात्मन् वद. नालं वा सकृदेव देव भवतः नालं वा सकृदेव देव भवतः सेवानतिर्वानुतिः सेवानतिर्वानुतिः पूजा वा स्मरणं पूजा वा स्मरणं कथाश्रवणमप्यालोकनं मादृशाम् कथाश्रवणमप्यालोकनं मादृशाम् स्वामिन्न स्थिरदेवतानुसरणायासेन किं लभ्यते स्वामिन्न स्थिरदेवतानुसरणायासेन किं लभ्यते। का वा मुक्तिरितः कुतो भवति चेत्, का वा मुक्तिरितः कुतो भवति चेत्, किं प्रार्थनीयं तदा, किं प्रार्थनीयं तदा। नालं वा सकृदेव देव भवतः सेवानतिर्वानुतिः, पूजा वा स्मरणं कथाश्रवणमप्यालोकनं मादृशां। स्वामिन्नस्थिरदेवतानुसरण यासेन किं लभ्यते, का वा मुक्तिरितः कुतो भवति चेत्, किं प्रार्थनीयं तदा। किं ब्रूमस्तव साहसं पशुपते, किं ब्रूमस्तव साहसं पशुपते, कस्यास्ति शम्भो भवद्धैर्यं चेदृशमात्मनस्थितिरियम्, कस्यास्ति शम्भो भवद्धैर्यं चेदृशमात्मनस्थितिरियम्, चान्यैः कथं लभ्यते, चान्यैः कथं लभ्यते। भ्रश्यद्देवगणं त्रसन्मुनिगणं, भ्रश्यद्देवगणं त्रसन्मुनिगणं, नश्यत् प्रपञ्चं लयं, नश्यत् प्रपञ्चं लयं, पश्यन्निर्भय एक एव, पश्यन्निर्भय एक एव, विहरत्यानन्द सान्द्रो भवान्, विहरत्यानन्द सान्द्रो भवान्। किं ब्रूमस्तव साहसं पशुपते, कस्यास्ति शम्भो भवद्धैर्यं चेदृशमात्मनस्थितिरियम्, चान्यैः कथं लभ्यते। भ्रश्यद्देवगणं त्रसन्मुनिगणं, नश्यत् प्रपञ्चं लयं, पश्यन्निर्भय एक एव, विहरत्यानन्दसान्द्रो भवान्। योगक्षेमधुरन्धरस्य, योगक्षेमधुरन्धरस्य, सकलश्रेयःप्रदोद्योगिनो, सकलश्रेयःप्रदोद्योगिनो, दृष्टादृष्टमतोपदेशकृतिनो, दृष्टादृष्टमतोपदेशकृतिनो, बाह्यान्तरव्यापिनः, बाह्यान्तरव्यापिनः। सर्वज्ञस्य दयाकरस्य भवतः, सर्वज्ञस्य दयाकरस्य भवतः, किं वेदितव्यं मया, किं वेदितव्यं मया। शम्भो त्वं परमान्तरङ्ग इति मे, शम्भो त्वं परमान्तरङ्ग इति मे, चित्ते स्मराम्यन्वहं, चित्ते स्मराम्यन्वहम्। योगक्षेमधुरन्धरस्य सकलश्रेयःप्रदोद्योगिनो, दृष्टादृष्टमतोपदेशकृतिनो, बाह्यान्तरव्यापिनः। सर्वज्ञस्य दयाकरस्य भवतः, किं वेदितव्यं मया, शम्भो त्वं परमान्तरङ्ग इति मे, चित्ते स्मराम्यन्वहम्। हरे श्रीनिवास।